सर्वेभ्यो नमस्कारः। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणे नमोऽस्तु ते। सप्तचत्वारिंशत्तमः श्लोकः। भ्रुवौ भुग्ने किञ्चिद्भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे। पदच्छेदः। भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुः मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरम् उमे। अन्वयः। हे उमे, हे भुवनभयभङ्गव्यसनिनि, त्वदीये किञ्चित् भुग्ने भ्रुवौ मधुकररुचिभ्यां नेत्राभ्यां धृतगुणं रतिपतेः सव्येतरकरगृहीतं प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरं धनुः मन्ये। देव्याः भ्रुवौ वर्णयति। भ्रुवोः धनुरूपेण निरूपणम् अस्ति। हे उमे, हे पार्वती, ओः शिवस्य मा लक्ष्मीः उमा इति कोशे सम्बुद्धौ उमे। हे भुवन भयभङ्गव्यसनिनि, भुवनानां जगतां भयस्य उपद्रवस्य भङ्गे नाशकरणे व्यसनं व्यग्रता तदेक प्रवणता अस्याः अस्तीति भुवनभयभङ्गव्यसनिनी तस्याः सम्बुद्धिः भुवनभयभङ्गव्यसनिनि। भुवनभयस्य दूरीकरणे त्वरास्ति अस्याः इति। जगद् भयभञ्जनशीले भीतभक्तजनत्राणदीक्षिते भयभूतानां मधुकैटभ महिषादीनां नाशने तात्पर्येण दुर्गादिवेषं गृहीत्वा लोकोपकारम् अकरोत् भगवतीति ध्वन्यते। त्वदीये भ्रुवौ रतिपतेः धनुः मन्ये। त्वदीये भवत्सम्बन्धिन्यौ भ्रुवौ, भ्रूः नेत्रोपरि भागस्थ रोमराजिः। द्विवचने भ्रुवौ तव भ्रूवल्ली रतिपतेः कामदेवस्य धनुः मन्ये। कीदृश्यौ भ्रुवौ? किञ्चित् भुग्ने, ईषत् न अत्यन्तं, भुग्ने अवाक्शृङ्गतया वलयिते वक्राकारे तव ईषत् कुटिले भ्रुवौ नम्रे भ्रूलते अहं रतिपतेः धनुः मन्ये। किंविधं धनुः मन्ये? मधुकररुचिभ्यां नेत्राभ्यां धृतगुणं रतिपतेः सव्येतरकरगृहीतं निगूढान्तरं च धनुः मन्ये। मधुकररुचिभ्यां नेत्राभ्यां धृतगुणं धनुः। षष्ठे श्लोके वयं कामदेवस्य आयुधानि ज्ञातवन्तः। धनुः पौष्पं मौर्वी मधुकरमयी इत्यादीनि। कामदेवस्य धनुर्गुणः मधुकरमयः अस्ति। धनुर्गुणः भ्रमरैः निर्मितोऽस्ति। अत्र भ्रमरवत् देव्याः नेत्रकान्तिः। मधुकररुचिभ्यां नेत्राभ्यां धृतगुणं धनुः इति।
देव्याः मधुकरकान्तियुतं विशालनेत्रयुग्मं धनुर्गुणः अस्ति। नेत्रस्य कार्ष्ण्यं भक्तानुग्रहव्यग्रतया चाञ्चल्यं च मधुकरसादृश्यं कल्पयति। मधुकररुचिभ्यां नेत्राभ्यां धृतगुणं धनुः मधुकररुचिभ्यां मधुकराणां भ्रमराणामिव रुचिः शोभा ययोः ताभ्यां भ्रमरमालासदृशाभ्यां नेत्राभ्याम् अक्षिभ्यां नयनाभ्यां धृतगुणं धनुः मन्ये। गुणः नाम मौर्वी ज्या शिञ्जिनी इति। धृतः सम्पादितः गुणः ज्यावल्ली यस्य तत्। भृङ्गायमाण नेत्रमौर्वीक रज्जुरूप मधुकरकान्तिसदृश नेत्रे देव्याः। भ्रुवौ धनुः नेत्रे धनुर्गुणः इत्युक्तम्। परन्तु धनुषः धनुर्गुणस्य च मध्यभागः न दृश्यते। सामान्यतया भ्रुवोः मध्ये नेत्रयोः मध्ये च अन्तरं दृश्यते ननु। तस्य कारणम् उच्यते। धनुः रतिपतेः सव्येतरकरगृहीतम् अस्ति। रतिपतेः रतेः पतिः तस्य कामदेवपत्नी रतिः। रतिपतेः मन्मथस्य सव्येतरकरगृहीतं सव्यः दक्षिणः तदितरः वामः स च असौ करश्च तेन गृहीतं। मन्मथस्य वामकरेण गृहीतं धृतं। वामदक्षिणयोः सव्यम् इत्यमरः। धनुः प्रायेण वामकरेण ध्रियते। पुनः निगूढान्तरं धनुः अस्ति। निगूढान्तरम् अन्तरं मध्यं निगूढं गुप्तं संवृतमध्यं निगूढम् अन्तरं यस्य तत्। कदा निगूढान्तरं भवति? प्रकोष्ठे मुष्टौ च स्थगयति सति। हस्तावयवः प्रकोष्ठः। कूर्परयोः अधः मणिबन्धपर्यन्त भागः प्रकोष्ठः इति उच्यते। यत्र वलयानि धार्यन्ते कनकवलयभ्रंशरिक्तप्रकोष्ठः इति मेघदूते प्रसिद्धम्। प्रकोष्ठे मुष्टौ च बद्धपाणौ अङ्गुलीनां ग्रन्थौ। मुष्टिशब्दः सप्तम्यां मुष्टौ। मुष्टौ च स्थगयति सति स्थगनम् आच्छादनं कुर्वति सति। प्रकोष्ठमुष्टिव्यवधानात् धनुर्मध्यं गुणमध्यं च न दृश्यते। यदा कामदेवः धनुः गृह्णाति तस्य मुष्टिः धनुर्मध्यभागं स्थगयति। तस्य प्रकोष्ठः ज्यायाः मध्यभागं च स्थगयति। अत एव तयोः मध्यभागं बहिः न दृश्यते। धनुषि वामहस्तेन गृह्यमाणे सति मध्यभागो मुष्ट्या स्थगितो भवति। ज्या तु प्रकोष्ठेन स्थगितो भवति। अत एव निगूढान्तरं निगूढमध्यभागः भवति। तव भ्रुवौ एतादृशं धनुः मन्ये चापं मन्ये। मन्ये अहं शङ्के उत्प्रेक्षयामि तर्कयामि। भ्रुवोः धनुरूपता अस्ति ननु। परन्तु द्वयोः भ्रुवोः मध्ये अवकाशः अस्ति। तर्हि कथं धनुः इति उच्यते? कन्दर्पस्य धनुराकर्षणवेलायां मुष्टिना धनुर्मध्यम् आच्छाद्यते तथा प्रकोष्ठेन तु धनुर्गुणः अपि आच्छाद्यते। अत एव मध्ये अन्तरं दृश्यते। हे उमे भ्रूयुगं न एतत् किन्तु कामेन वामहस्तेन गृहीतं धनुः इदम्। एतत् न नेत्रयुगं किन्तु मधुकरमयी मौर्वी। मुष्टिधृतत्वात् धनुर्मध्यं न उपलभ्यते। तथा प्रकोष्ठाच्छादितत्वात् मौर्वीमध्यमपि न उपलभ्यते इति अत्युत्कृष्टं वर्णनम् आचार्येण कृतम्।
भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।